मानस यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वंजिकातिभेषजम् सन्नो अस्तुद्विपदे सञ्चतुष्पदे ओम् शान्ति शान्ति शान्तिः। बाहुमात्रा इदम् अहम् वलकमिति वलकम् इति वपामि यम् नः समानः यम्
असमानः निजखानेति निजखानादिति आहादौ वाव पुरुषौ यः च एव समानः यः च असमानः एव अस्मै हेतौ वलकमिति वलागम् निखनदगिति निखननः सन्दृह्णाः प्राणा इति प्राणाः नासमिति भिनत्ति तस्माद् असंभिन्ना इत्यसंभिन्नाः प्राणादि प्राणाः अपहवेति नगति तस्माद् आर्द्राः अन्तरतः प्राणादि प्राणाः एवमतिर्दिगवामतिः अवेति नगति पूर्वैयवः प्राणादि प्राणाः प्रवा इत्युपारवाः प्राणेष्विति प्राणेषु एव ऊर्जौ दधाति बर्हिः अवेति स्नाति तस्माद् लोमसाः अन्तरतः प्राणा इति प्राणाः आज्येनाम् व्याघातगतिः आघातगतिः वै आज्यो प्राणा इति प्राणाः प्रवा इत्युपारवाः प्राणेष्विति प्राणेषु एव तेजः दधाति हनु इति वै एते इति अधिसवने ृह्णे असन्दृह्णेः हि अनु इति असो इति खलो दीर्घसोमै दीर्घसोमे सन्दृज्ये इति सन्दृज्येः धृतेः शिरः वै एतत् यज्ञस्यायत् हविर्धानमिति हविः धानम् प्राणा इति प्राणाः उपरवा इति पारवाः अनु इति अधिशवने इत्यधिशवने जिह्वा चर्म ग्रावाणः दन्ताः मुखौ आहवने जगत्याः नासिका उत्तरवेदिरित्युत्तरा वेदिः उदरौ ददः यदा खलु वै जिह्वया दस्विति ददशु इति खादति अथा मुखौ गच्छति कदा मुखौ गच्छति अथा उदरौ गच्छति तस्माहादेहविद्धाना इति हविः धाने चर्मणे ग्रावभिरिति ग्रावाभिभिडुत्येत्यभिडुत्याहवने जगित्याहवनीये हुत्वाञ्चः परेत्येति परा इत्या सदसि भक्षयन्ति यः वै राज इति वीराजः यज्ञमुखे द्वहं वेदाद्वहे एव येनाहम् यं वै विराटति वीराटेतस्यै त्वके चर्म ऊधः अधिशवने इत्यधिशवने स्नाः उपरवा इत्युपारवाः ग्रावाणः वत्साः ऋत्यान्ति सोमः पयः यः एवम् वेदाद्वहे एव येनाहम् चत्वारात् धृष्टजाने उपेति वपति योनिः वै यज्ञस्य चत्वारम् यज्ञस्य दयोनित्वा चेतसयोनि त्वाया देवाः वै यज्ञम् परेति अजगन्दाताम् आग्नेयेद्धादित्याग्ने इद्धाद् पुनः अपेति अजगन् एतद् वै यज्ञस्य अपराजितमित्यपराजितम् यत् आग्नेयेद्धमित्याग्ने यत् आग्नेः धारित्याग्ने इद्ध्याते धिग्मियान् विहरति एव यज्ञस्य अपराजितमित्यपराजितम् ततः एव पुनः पराजित्येति पराजित्या इव खलु वै एते यन्ति ये बहिर्पवमानमिति वै पवमान सर्पन्ति महि पवमानगिति महिः पवमाने स्तुते आहाग्नेरित्यग्ने अग्नेरिति हरावरिः तृणाति पुरोडासान् हरौ कुरो इति यज्ञम् एवाभजित्येत्यपाजित्या पुनः तन्मानाः यन्ति अङ्गारैः द्वे इति सवने इति वीति हरति सदा कापि हृदयमो सुशक्रत्वा एत सुशक्रत्वायाग्ने समिति भरति एवा येन ते धृष्टजाः वै अवक्ष्मे लोके सोमम् अरक्षन् तेभ्यः अधीति सोमम् एते अहरन् तम् अन्ववायन्नित्यनो अवायन् तम् परीति अभिसन्नेजः एवम् वेदा विन्दते परिवेष्टारमिवेष्टारम् ते सोमभिधेनेति सोमाभिधेनाभिधे आद्यन्ता ते देवेषु सोमभिधमिति सोमाभिध अयि छन्दातान् देवाः अब्रुवन् द्वे नामने ते क्रोध्वम् अथ प्रेति वाह आप्स्यथा न वाह इति आग्नयः वै
ब्राह्मणार्धोगाहम् प्रेति आप्रवन्न आहवनीयः होत्रीयः मार्जालीयः तस्मात् देशो चुक्वते अतिहायेत्यतिहाय वहते करोति सोमपीठेनेति सोमापीठेन आद्यन्ता देवाः वै याः प्रागेः आहुतेरित्याहुतेः अजुहवः ये पुरस्ताः ते असुराः आसन् तानेताभिः प्रदेशेः ये पश्चात् असुराः आसन् तानेताभिः अपेति अनुदन्ता प्राचेः अन्याः आहुते इत्याहुतयः भुजन्ते प्रत्यङ् आसीनः दिक्नियान् आघारयति आघारयति पश्चात् च एव पुरस्ताः ते च यजमानः भ्रातृव्यान् प्रेति नुदतेः तस्माहादेवाचेः प्रजा इति प्राजाः प्रेति वीयन्तेः प्रतीः जायन्तेः प्राणादि प्राणाः वै यते यतेजाः यद् धर्यः प्रत्यङ्गजान् सर्वे सर्वेदे प्राणान् प्राणादि गर्भेदे प्रमायुग इति प्रामायुगः स्यादेनाभिः वै एषा यज्ञस्यागतिर्होता ऊर्ध्वः खलु वै नाभिः प्राण इति प्राणः अवाङ् अपानगित्य प्राणः यत् अध्वर्युः प्रत्याङ्ग होतारम् अधिसर्पेदित्यति सर्पेद अपानगित्यपाहने प्राणमिति प्राणम् दध्यादेन अध्वर्युः उपेति गायेते वाग्वीर्यः वै अध्वर्युः एकते अध्वर्युः उपगायेत्युपाग न अध्वर्योपेति गायते वाग्वीर्य प्रमायुग इति प्रामायुगः स्यात् अध्वर्युः उपेति गायते वाग्वीर्यकिति वाग्वीर्यः वै अध्वर्युः गत अध्वर्युः उपकायेत्युपाकायेत् गात्रेतुर्गात्रे वाचं सम्प्रेति गच्छेते उपदासुकेत्युपादासुकास्य वाग् स्यात् ब्रह्मवाचनगति ब्रह्मवाचनः वदन्ति न असङ्गच्छ सोमेः अध्वर्योः प्रत्याङ्ग सदः अतीति यात् अथा कथा दाक्षिणानि होतुः एति यामः हि सः तेषाम् कस्मै देवाः यामहु वाहा यामौ वाहान्विति ज्ञास्यन्ति इति उत्तरेणेत्युत्तरेण आग्नेः भ्रमित्याग्नेभ्रम् परीत्येति परीत्या ज्योति दाक्षिणानि न प्राणानिति प्राणान् समिति गृहतीति अन्ये उप्यन्तेः न अन्येयान् निवपतीति निवपतीतेन तान् प्रीणाति यान् न निवपतीति निवपतीयत दिशति तनो दिशति तेन तान् स्वर्गादेवः काय वै तानि लोकाय भूयन्ते हे गते वै सज्जनानि द्वाभ्याम् कारः पत्यकृतिकारः पत्येः द्विपादति द्वीपात् यजमानः प्रतिद्धित्याम् प्रदेशते आग्ने ग्नेद्धेः जुहोति अन्तरिक्षे एवायेति क्रमतेः आहवनीयैतावनीये जुहोति सुवर्चनम् सुभागम् एवायनम् लोकम् गमयति देवान् वै स्वर्गम् सुभागम् लोकम् यतः रक्षागुंसि अशिकाकम् सन्नेते सोमेन राज्ञा रक्षागुंसि अपहत्येत्यपहत्या अप्तुम् आत्मानम् कृत्वा स्वर्गम् सुभागम् लोकम् आयन्ने रक्षसाम् अनुपलाभायेत्यनुपलाभाय आत्मः सोमः भवति अथ वै सज्जनानि जुहोति रक्षसाम् अपहत्या इत्यपहत्य त्वाम् समातनोकृतिः तनोकृतेभ्यः इति आहातनोकृति तनोकृतिः एषः द्वेषोऽभ्यकिति द्वेषाभ्यान्यकृतेभ्यन्याकृतेभ्यः इति आह अन्यकृतानि कन्याकृतानि हि रक्षांसि यन्तासेवरुथम् इति आह उरु नः स्मृति इति वावा एतत् आह जुषाणः अप्तुः राज्यस्य वेतो इति आह अप्तुम् एवागजमा कृत्वा स्वर्गमिति वहागम्
लोकं गमयति रक्षसाम् अनुपलाभायेत्यनुपलाभायायेति सोमं ददते येति ग्रावण्णायेति वायव्याने येति द्रोणकलशमिति द्रोणकलशमुदति पत्नीः येति निघन्ति अन्विति अनागुंसि प्रेति वर्तयन्ति यावत् देवास्यास्ति तेन सह सुवर्तमिति द्वहाकं लोकं येति नयवत्येति नयावत्याहारचाग्नेद्रैत्याग्नेद्रेः जुहोति सुवर्गस्य द्वहाकस्य लोकस्याभिनीत्याभिनीति ग्राविण्णः वायुजानि द्रोणकलशमिति द्रोणकलशम् आग्ने ग्निद्रेः उपेति वासयति वीतिः एनम् तैः गृह्णते यत् सः उपवासये दुःखुपावासयेत् अभुवायेत सौम्या प्रेतिपादयति स्वया देवायनम् देवतया प्रेतिपादयति सदहासीदिति सिदा इति आहारजुः एवायेत यजमानः वै एतस्य पुरा भवति एषः महादेवा सवितः सोमः इति आहार प्रचोदयति सवित्रे प्रोदः एव देवताभ्यः सम्प्रेति गच्छति एतत् त्वम् सोमादेवः देवान् उपेति अकाः इति आहारेवः हि एषः सन् देवान् उपेति कृपायति इदम् अहम् मनुष्यः मनुष्यान् इति आह मनुष्यः हि एषः सन् मनुष्यान् उपैतीत्युपायेति एतत् जुहो न ब्रूयात् अप्रजा इत्यप्रजाः अपसुः विद्यमानः सः पृथगेति प्राजगा सः राजः पोषेण इति आह पृथगेति प्राजगाः एवापसुभि सः इमं लोकम् उपावर्तत इत्युपा आवर्तते नमः देवेभ्यः इति आह नमस्कार इति नमःकारः देवानाम् सुधेति स्वाधा पितृभ्यगिति पितृभ्यः इति आह सुधाकारगति सुधाकाराय पितृणाम् अहम् निजति वरुणस्यापासात् इति आह वरुणपासादिति वरुणापासात् एवानिरति मुच्यतेः अग्नेः व्रतपद इति व्रतापतेः आत्मनः पूर्वादनोः आदेयेत आदेया इति आहुः कः हि तत् वेद यदेवसीयान् स्वेवसेः भूते पुनः वा ददातीना वा इति ग्रावाणः वै सोमस्य राज्ञः मलिम्लसेनेति मलिम्लोसेनायः एवम् विद्वान् ग्रावण्णः आगेद्रैत्याग्निद्रेः उपवासयति उपवासगति नायनम् मलिम्लोसेनेति मलिम्लोसेना विन्दति वैष्णव्यारुचा हुत्वायुवम् च्छायति वैष्णवः वै देवतया एवायनौ देवतया अच्छायति अदिति अन्यान् अन्यान् उपेति अगाः इति आह अदितिः अन्यान् येति न अन्यान् उपैति उपायते अर्वाके स्वाहा परैः अमिदम् परः अवरैः इति आह अर्वाकैः परैः विन्दति परः अवरैः तम् त्वाहारुषेः वैष्णवम् देवगज्याय इति देवायज्याय इति आह देवगज्यायागति देवागज्यायैः जुषदे देवः त्वाः सुपिता मध्वाहो इति आह तेजसा देवायनम् अनक्ति ओढधे रागस्वायनम् स्वधिरैस्वाधिदेः मायनम् जगुंसिः इति आह वज्रः ष्वाढतेः वृक्षस्य बिभ्यतः प्रथमेन सकलेन सह तेजः परेति पतति यः प्रथमः सकलः परापतेदिति परापते एतेताम् अभीति हरेत् सतेत् समिति साधेवायनम् इति हरति मे वै लोकाः युपाद् प्रगतः अग्रे नाम लेखैः अन्तरिक्षम् मध्ये नामाहिगुंसिः इति आहायेभ्यः एवायनम् लोकेभ्यः समयति
वनस्पते शतवर्षति शतावर्षाति रोहाति आवृशन आवृशने ज्योतिरस्मादित्या आवृशनाद क्षणाहं भुजागं सहते सहस्रवर्षा सहस्रावर्षा वीति वयं रुहे माति आह आचरमित्या एति शास्तेः अनक्षसङ्गमित्यनक्षासङ्गम् विश्चेते गते सङ्गमित्यक्षासङ्गम् निश्चेते अथ एषमित्यथः येषाम् यजमानस्य प्रमायकमिति प्रामायकम् स्यात् यम् कामयता प्रतिष्ठितमित्यप्रतिष्ठितः स्यात् इति आरोहमित्यारोह अस्मैः वृश्चेते वै वनस्पतीनाम् अप्रतिष्ठितगित्यप्रतीक्षितः अप्रतिष्ठितगित्यप्रदेशितः एव भवति यम् कामयेता अपशुः स्यात् इति अपर्णम् तस्मैः शुष्काग्रोः वृश्चेते येषः वै वनस्पतीनाम् अपशव्याः अपशुः एव भवति यम् कामयेता पशुमानिति पशुमान् स्यात् इति बहुपर्णमिति बहुपर्णम् तस्मै बहुसागमिति बहुसागम् ऋषेः वै वनस्पतीनाम् पशौजः पशुपानति पशुपानेव भवति प्रदेशितमिति प्रदेशितम् ऋषेमस्येति प्रतिष्ठाकामस्याः वै वनस्पतीनाम् प्रतिष्ठितमिति प्रदेशितः याः समे भूमेः स्वातिजोनेः रूढाः प्रतीतिरेव या प्रत्यङ्ग उपनदयितुपानतः तां ऋषेः हि मे अभीति उपनदयित्युपानतः पञ्चारत्निमिति पञ्चारत्न्यो तस्मैः वृश्चेते यम् कामयेता उपेति येणमुदरयेत्युदरः यज्ञः निमेते इति पञ्चाक्षते पञ्च अक्षराः पङ्क्तिः वाङ्गः यज्ञः उपेति येणरयेत्युदरः यज्ञः नमति षडरत्निमिति षड् अरत्यो कामस्येति प्रतिष्ठा कामस्य षट् वैर्दवहादुषु एव प्रतीति तिष्ठति सप्तारत्यमिति सप्तारत्यम् पशुकामस्येति पशुकामस्य सप्तपदे सप्तापदाः शक्वरी पशवः शक्वरी पशून् एवावेति तेजस्कामस्येति तेजः कामस्य त्रिवृतेति त्रिवृता सोमेन संमितमिति संमितः तेजः त्रिवृतेति तेजस्वी एव भवति एकादशारत्यमित्येकादशारत्य इन्द्रियकामस्येति इन्द्रियकामस्य एकादशाक्षरेत्येकादशाक्षराः तुष्टके इन्द्रियम् तुष्टके इन्द्रियावी एव भवति पञ्चदशारत्यमिति पञ्चदशारत्यहम् भ्रातृवदगिरि भ्रातृव्यावतः पञ्चदशैति पञ्चदशः वज्रः भ्रातृव्याभिभूत्यागिति भ्रातृव्याभिभूतिः सप्तदशारत्यमिति सप्तदशारत्नम् प्रजागामस्येति प्रजागामस्य सप्तदशैति सप्तादशः प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्तेः एकविंशत्यरत्नमित्येकविंशति अरत्यम् प्रतिष्ठागामस्येति प्रतिष्ठागामस्य एकविंशैत्येकाविंशः सोमानाम् प्रतिष्ठे प्रतिष्ठा प्रतिष्ठित्या प्रदेशितिः अष्टाशीतिः भवति अष्टाक्षराः गायत्री तेजा गायत्री गायत्री यज्ञमुखमिति यज्ञमुखम् तेजसा एव गायत्र्या यज्ञमुखेनेति यज्ञमुखेन सामेत इति सामिकान्तरिक्षाय त्वा दिवे त्वाहा इति आहायेभ्यः एव लोकेभ्यः प्रेति उक्षति पराञ्चम् प्रेति उक्षति पराङ् इव हि सुवर्ग इति त्वः कः लोकः क्रूरम् इव वै एतत् करोति यत् घनति अपः अवेति नयति शान्तिः अवमतिरिति अवमतिः अवेति नयति ऊर्ग वै अवः यजमानेन यूपः संहित इति संहितः यावान् एव यजमानः तावतीम् एव अस्मिन् अशीति बलिवेति तृणादिपितृदेवत्यमिति पितृदेवत्यम् हि एतत् यत् निघातमिति निघातम् यत् बलिः अनवस्तीर्य मिलियात् पितृदेवत्य इति पितृदेवत्यः निखात इति निखातः स्यात् बलिः अवस्तीर्येत वास्तीर्यामिति अस्य
योपस्यागतोर्ध्वं दिशालाहते देशाहं गते भागधेयमिति भागा तानि एव तेन प्रीणाति देवाः वै देहे प्रेति सुजः अहरन्ने प्रेति योपं हुते मन्यन्तागज्ञवेशजज्ञावेशजं वै इदं कुर्मः इति ते प्रस्तरमिति प्रातरं सुजां निष्क्रयणमिति अवश्यन्ने प्रेति प्रस्तरमिति प्रातरं हरति जुहोति स्वरं अयज्ञवेशसाय साध्याः वै देवाः अस्मिन् लोके आसन्ने अन्यते किं च न मिषते ते अग्निम् एव अग्रजे मेधाय अलभन्त न हि अन्यत् आलम्भ्यमित्याह लम्भ्यम् अविन्दन् रतः वै इमाः प्रजाः प्रेति अजायन्तागत अग्नौ अग्निम् अधित्वा प्रहरतीति प्राहरति प्रजानामिति प्राजानाम् प्रजननायेति प्राजननाय रुद्रः वै येनः यत् अग्निः यजमानः पशुः यत् पशु आलभ्येत्यालभ्य अग्निम् मन्थेत् रुद्राय यजमानम् अभिति दध्याते प्रमायुक इति प्रामायुकः स्यात् अथो इति खलु आहो अग्निः सर्वाः देवताः हविः एतत् यत् पशुः इति यत् पशुम् आलभ्येत्यालभ्य अग्निम् मन्थति हव्याय एव सन्नायेत्यासन्नाय सर्वाः देवताः जनगति उपाकृत्येत्युप आकृत्य एव मञ्चः तत् न इव आलब्धमित्यालब्धौ न इव अनालब्धमित्यनाः लब्धम् अग्नेः जनित्रौ असि इति आह अग्नेः हि एतत् जनित्रम् वृषणौ स्थः इति आह वृषणौ हि एतौ उर्वशी असि आयुः असि इति आह मिथुनत्वायेति मिथुनत्वाय घृतेन अग्ने इति वृषणम् दधाताहम् इति आह वृषणम् हि एतैति दधाते इति ये इति अग्निम् गागत्रम् छन्दः अनुप्रेति जागस्वागिति आह छन्दोभिरिच्छन्दः एवायेनम् प्रेति जनयति अग्रजे मक्षमानायान्विति ब्रूहि इति आह सावित्रीम् अन्विति आह सवितृप्रसूतकति सवितृप्रसूतः एवायेनम् मन्थति जाताय अन्विति ब्रूहि प्रक्रियमाणायति प्रक्रियमाणाय अन्विति ब्रूहि इति आह काण्डे काण्ड इति काण्डेः काण्डेः एवायेन क्रियमाणे समिति अर्थयति गायत्रीः सर्वाः अन्विति आह अन्विति आह गायत्री छन्दा इति गायत्रा छन्दाः वै अग्निः स्वेन एव छन्दसा समिति अर्थयति अग्निः पुरा भवति अग्निम् मथित्वा प्रेति हरति तौ सम्भवन्ता विधि सम्भवन्तो यजमानम् अभि समिति भवतः भवतम् नः समनसा विदिशा मनसौ इति आह शान्ति प्रहृत्येति प्राहृत्य ज्योति जाताय एव अस्मैः अन्नम् अभिति दधाति राज्येन ज्योति एतद् वै अग्नेः प्रियम् धामायत् आज्यम् मृगेण एव धाम्ना समिति अर्थगति अथोगति तेजसा इषे त्वाहागिति बहिः यदि दत्तेः इच्छते एषः यः यजते उपवीरित्युपावीः असि इति आह उपेति येन आकरोतीत्याकरोति उपोति देवाने देवीः विषः अगुः इति आह दैवीः यदाः विषः सतीः देवान् उपयन्ति इत्युपायन्ति वह्नीः उशिजः इति आहारिजः वै वह्नयः उशिजः तस्मात् एवम् आह बृहस्पते धारय वसूनि इति आह ब्रह्मा वै देवानाम् बृहस्पतिः ब्रह्मणा एवास्मै वसून् अवेति रुन्धेः हव्यातेः स्वदन्ताहम् इति आह स्वदयति येनाने देवा त्वष्टः वसूरन्वा इति आह त्वष्टाः वै पशूनाम् मिथुनानाम् रूपकृति रूपाकृते रूपाम् एव पशुषु दधाति रेवतीः नमध्वम् इति आह पशवः रेवतीः पशून् एव अस्मैः रमयति देवस्य प्राहाद्विदुः प्रसवयति प्रासवे इति रसनाम् एति दत्ते प्रसूहत्या इति प्रासूत्यैः अश्विनाः बाहुभ्यामिति बाहुभ्याः
इति आह अश्विनो हि देवानाहं मध्वर्योगिति आस्ताहं पूर्णः हस्ताभ्याम् इति आह रतस्याद्वाहा देवः विरिदेवा हविः पाशेन येति रभेः इति आह सत्यं वै रतं सत्येन एवा येन ऋतेन येति रभतेः अक्षया परिधि हरति वध्यं हि प्रत्यञ्चं प्रतिमुञ्चन्तीति प्रतिमुञ्चन्ति व्यावृत्या इति वि आवृत्ते धर्षा मानुषाः इति नीति युनक्ति धृतेः अध्यगच्छतेभ्यः त्वाः ओढधीभ्यगिच्योढधीभ्यः इति आहाभ्यैत्यतेभ्यः हि एषः ओढधीभ्यगिच्योढधीभ्यः सम्भवतीति सम्भवति यत् पशुः अपां पेरुः असि इति आह एषः हि अपां पाता याः मेधाया आरभ्यत गित्याहारभ्यते स्वात्तम् श्रुते सदेवमिति सा देवमहोहव्याम् आपः देवीः स्वदता येनम् इति आह स्वदगति देवा येनम् उपरिष्टा ते प्रेति उक्षति उपरिष्टा ते देवा येनम् मेध्यम् करोति पाययति अन्तरतः देवा येनम् मेध्यम् करोति अधस्ता ते उपेति उक्षति सर्वतः देवा येनम् मेध्यम् करोति अग्निना वै होत्रा देवाः असुरान् अभीति अभवन् अग्नये समिध्यमानायेति संयुध्यमानाय अन्विति ब्रूहि इति आह भ्रातृव्या विभूत्यागति भ्रातृव्या अभिभूतिः सप्तदशे सप्तादशामिधेनीरिति सामिधेनीः अन्विति आह सप्तदशगिति सप्तादशः प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्ति सप्तदशे सप्तादशा अन्विति आह द्वादशा मासा आह पञ्चारतवः सः संवत्सरगिति संवत्सरः संवत्सर मिति संवत्सरा प्रजा इति प्राजाः प्रेति जागन्तेः प्रजानामिति प्राजानाम् प्रजननायति प्राजननाय देवाः वै सामिधेनीरिति सामिधेनीः अनुच्छेत्यनुच्या यज्ञाम् नान्विति अपश्यन् सः प्रजापतिरिति प्रजापतिः तोष्णीम् आघारमित्याघारम् यदि अघारयते ततः वै देवाः यज्ञम् अन्विति अपश्यन् यदि आघारमित्याघारम् आघारयतीत्याघारयति यस्या अनुख्यात्या इत्यनुख्यातिः असुरेषु वै यज्ञः आसीत् तम् देवाः तोष्णीको होमेनेति तोष्णीम् होमेन अवृञ्जत यद् तोष्णीम् आघारमित्याघारम् आघारयतीत्याघारयति भ्रातृव्यस्या एव तत् यज्ञम् वृन्देः परिधीरिति परिधीन स्मृति माष्टि देवा येनानेत्रे स्त्रेदिति त्रिः त्रिः त्रिमिति माष्टि त्रियावृतिति आवृतेः यज्ञः अधोजिति रक्षताम् अपहत्या इत्यपहत्यैः द्वादशा समिति पच्यन्तेः द्वादशा मासाः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सरम् एव प्रीणाति अधोगिति संवत्सरमिति संवत्सरम् एव अस्मै उपेति दधाति स्वर्गस्य सुभागस्य लोकस्य समष्ट्या इति अष्टैः शिरः वै एतत् यज्ञस्य यत् आघार इत्याघारः अग्निः सर्वाः देवताः यत् आघारमित्याघारम् आघारयतीत्याघारयति शीर्षतः एव यज्ञस्य यजमानः सर्वाः देवताः अवेति रुन्धेः शिरः वै एतत् यज्ञस्य यत् आघार इत्याघारः आत्मा पशुः आघारमित्याघारम् आघार्ये आघार्या पशुं समिति अनक्ति आत्मन् एव यज्ञस्य शिरः प्रतीति दधाति समिति ते प्राण इति प्राणः वायुनाः गच्छताहम् इति आह वायुदेवत्य इति वायुदेवत्यः वै प्राण इति प्राणः वायौ एव अस्य प्राणमिति प्राणौ दधाति समिति यजत्रैः अङ्गानि समिति यज्ञपतिति यज्ञापतिः आशुषेत्याः इति आह यज्ञपतिमिति यज्ञा पतिम् एवास्यादमित्यादिरोपति विश्वारुपहावै त्वात्वः उपरिष्टात् पशोमभीति अवमीति तस्मात् उपरिष्टात् पशोः न अवेति चिन्ति यद् उपरिष्टात् पशोम् समनक्ति सम् अनक्ति मेध्यो एवा धेनुः करोति द्विजः वृणीतेः छन्दागुंसि एव वृणीतेः सप्ता वृणीतेः सप्ता ग्राम्याः पशवः सप्ता
चारण्याः सप्ता छन्दांसि उभयस्यावरुध्या इत्यवरुध्यैः एकादशा प्रकाजानि निप्राजानि गच्छति एकादशा वै पशवः प्राणानि प्राणाः आत्मा एकादशा यावान् एव पशुः तं प्रेति यजति वपाम् एकः प्रेति सगेः आत्मा एव आत्मानं प्रेति सगेः वज्रः वै स्वधेति निस्वादितिः वज्रः उपसकलैति योपा सकला घटाम् खलु वै देवाः वज्रम् कृत्वा सोमः अघ्नन्य गतेनाक्तौ पशु यथाति आह वज्रेणेह कृत्वा ये लभते परि अग्नि करोति सर्वाहुतमिति सर्वाहुतम् एवागेनम् करोति अस्कन्धाया अस्कन्नम् हि तते हुतस्य स्कन्दति त्रिः पर्यग्नि परि अग्नि करोति त्रिया वर्जिति आवते हि यज्ञः अथोगति रक्षसामपहत्यापराहते ब्रह्मवादिनगति ब्रह्मावादिनः वदन्ति अन्वारभ्यगित्यनो आरभ्य पशो न अन्वारभ्यगित्यनो आरभ्याः इति मृत्यवेदमयेषः नीयते यत् पशुः तां यत् अन्वारभेते तनो आरभेता प्रमायणैः प्रामायणः यजमानः स्यात् अधो इति खलु आहुः स्वर्गाय वै एषः लोकाय नीयते यत् पशुः इति रघुना अन्वारभेदे तनु आरभेदा स्वर्गादिस्वहागादे लोकादिगमानः श्रवणेभ्याम् अन्वारभदगित्यनु आरभते तत् न इव अन्वारब्धमित्यनु आरब्धम् न इव अनन्वारब्धमित्यनो आरब्धम् उपाप्रेति देवेभ्यः इदम् हि कर्म रेवतीः यज्ञपतिमिति यज्ञ ेति प्रियाधायेति विशदा इति आहागथागचरति यथा गजुः देवायेतत् अग्निनाः पुरसादयेति रक्षतामपहत्या इत्यपाहत्यैः पृथिव्याः सम्रज इति सम्रजः पाहि उपेति अस्ति अस्कन्दाय अस्कन्नं हि तत् यत् बर्हि स्कन्दति अथोगिति बर्हिषतमिति बर्हि शतौ देवायेनम् करोति पराङ् यदि वर्तते हर्योः पशोः सम्ज्ञप्यमानादि सम्ज्ञप्यमानात् पशुभ्यः पशुभ्यः एव तद् नीतिभूतेः आत्मनः गच्छति श्रियम् प्रेति पशो न आप्नोति यः एवम् वेदा पश्चाल् लोकेति पश्चात् लोकाः वै एषा प्राची उदानीयते यत् पत्नी नमः ते आतानेत्यातामा इति आह आदित्यस्या वै रस्मयाः आतानायिका आतानाः तेभ्यः एव नमः करोति अर्वा प्रेति इति आह भ्रातृव्यः वै अर्वा भ्रातृव्यापनोत्या इति भ्रातृव्या अवनोत्ये घृतस्या कुल्याः प्रजेता सह राजा पोषेण इति आह आचितमित्या शुद्धायवः इति एतत् श्रेयो वसीय आयत्सम्भूतम् भूतम् यत्र हेतु प्रधानाभान् सम्भान् ज्योतिष्माग्रस्तेजस्वानादभग्रस्तपन्नभितपन् रोचमान शोभन शोभमान कल्याणः
प्राणानिति प्राणान् सुकृच्छति वाग्देहे इति व्यायताम् प्राणयति प्राणः देहे इति प्रागताहम् इति आह प्राणेभ्यगति प्राणेभ्यः एव सुजम् समयति सा प्राणेभ्यगति प्राणेभ्यः अधीति पृथिवीम् सुखप्रति विशति ताम् अहोभ्यामित्यहाभ्याहम् इति नीति नयति अहोरात्राभ्यामित्यः रात्र
ताभ्याहम एव पृथिव्यै सुजौ समयति ओषधे स्वाजेनम् स्वधितैति स्वाधिते हेमानम् इति आहा वज्रः वै स्वधितिरिति स्वाधितिः साङ्गी पार्श्वतः इति क्षति मध्यतः हि मनुष्याः आच्छन्ति तिरश्चीनौ यदि अनुचीनौ हि मनुष्याः आच्छन्ति इत्याच्छन्ति आवृत्ति रक्षसाम् भागः असि इति स्थविमतः बर्हिः अत्वा अपेति अस्यति अस्मा एव रक्षागंसि निरवदगत इति निहि अवदगते इदम् अहम् रक्षः असमम् तमः नयामि यः अस्मान् वेष्टियम् च वयम् विष्मः इति आहद्वौ वा पुरुषौ यम् च एव द्वेष्टि यः च येनो द्वेष्टि तौ उभौ अधमम् तमः नयति इषे त्वाः इति उदिति खिलति इच्छते इव हि एषः यः यजते यत् उपतृञ्जाच्युपातृञ्जात् रुद्रः अस्य पशून् धातुकः स्यात् यत् न उपतृञ्जाच्युपातृञ्जात् अयता स्यात् अन्यया उपतृणत्युपातृणत्ये अन्यया नाधृतिः घटे राजा वा पृथिवी वा पृथिवीः प्रेति ओर्ण्वाथाम् इति आहाद्या वा पृथिवी इति द्यावाः पृथिवी एव रसेना अनक्ति अच्छिन्नः रायः सुवीरगिति सुवीरः इति आहा यथा गजरिति यथा यजुः एवायेतत् क्रूरम् इव वै एतत् करोति गत वपा उच्छिदतीत्युत् छिदति उरु अन्तरिक्षम् अन्वितिः इति आहा शान्तिः प्रेति वै एषः अस्मात् लोकात् चमतेः यः पशुम् मृत्यवे नीयमानम् अन्वारभत इत्यनु आरभते वपाश्रपणी इति वपाश्रपणी पुनः अन्वारभत इत्यनु आरभते अस्मिन् एव लोके प्रतीति तिष्ठति अग्निनाः पुरस्ताहात् इति रक्षसाम् अपहत्या इत्यपाहत्यैः अथो इति देवताः एवाहव्येनान्विति यो दीक्षामतिरे जगति सप्ताहम् प्रचरन्ति सप्त वैशीर्षण्या प्राणाः प्राणादीक्षा प्राणेरेव प्राणान् दीक्षामवरुन्धे पूर्णाहृतिमुत्तमान्युहोति सर्वमै पूर्णाहृतिः सर्वमेवाप्नोति अथो इयम् वै पूर्णाहृतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदया स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदया स्वाहा పేరుల ముత్యాల